शिव तांडव स्तोत्रम। जटाटवी गलज्जल प्रवाह पावित स्थले गलेवलम्ब्य लंबितां भुजंग तुंगमालिकां डमड्डमड्डमड्डमन्निनादवड्डमर्वयं चकार चंडतांडवं तनोतु नः शिवः शिवम्। जटागटाः सम्भं भ्रमन्निलिम्प निर्झरी विलोल विचिवल्लरी विराजमानमूर्धनि तगद् तगद् तगज्ज्वलल्ललाटपट्टपावके किशोर चंद्रशेखरे रतिर्मम त्वमन्मनि। धराधरेन्द्र नंदिनी विलास बंधुर स्फुरत् तगद् तगद् तगज्ज्वलल्ललाटपट्टपावके किशोर चंद्रशेखरे रतिर्मम त्वमन्मनि। ललाट चत्वरज्वलद्धनञ्जय स्फुलिङ्गभा निपीत पञ्चसायकं नमन्निलिम्पनायकं सुधामयूखलेखया विराजमान शेखरं महाकपालि सम्पदे शिरोजटालमस्तु नः। करालबालपट्टिकादगद्दगद्दगज्ज्वलद्धनञ्जयाधरीकृत प्रचण्ड पञ्चसायके धराधरेन्द्र नन्दिनी कुचाग्र चित्रपत्र प्रकल्पनायक शिल्पिनी त्रिलोचने रतिर्मम। नवीन मेघ मंडली निरुद्ध दुर्धर स्फुरत् कुहू निशीत नीतमः प्रबंधबद्ध कंदरः निलिम्प निर्झरी धरस्तनोतु कृत्य सिंधुरः कलानिधान बंधुरः श्रियं जगद्धुरंधरः प्रफुल्ल नील पंकज प्रपंच कालिं प्रभावलंबि कंठ कंडली रुचि प्रबद्ध कंदरम स्मरच्छिदं पुरच्छिदं भवच्छिदं मखच्छिदं गलच्छिदं दकच्छिदं तमन्तकच्छिदं भजे। अगर्व सर्वमंगला कला कदम्ब मंजरी रस प्रवाह माधुरी विजृंभणा मधुव्रतम स्मरांतकं पुरांतकं भवांतकं मखांतकं गजांतकांतकांतकं तमन्तकांतकं भजे। चयत्वदब्रवी भ्रमभ्रमद्भुजङ्गमश्रेयसी धनञ्जयाहुतिकृत प्रचण्ड पञ्चसायके धराधरेन्द्र नंदिनी कुचाग्र चित्रपत्रक प्रकल्पनायक शिल्पिनी त्रिलोचने रतिर्मम। सदा शिवं भजाम्यहं शाश्वतं शिवालयं महाकाल महायोगिनं महातांडव साक्षिणं। शिव तांडव स्तोत्रम। जटाटवी गलज्जल प्रवाह पावित स्थले गलेवलंब्य लंबितां भुजंग तुंगमालिकां डमड्डमड्डमड्डमन्निनादवड्डमर्वयं चकार चंडतांडवं तनोतु नः शिवः शिवम्। जटागटाः सम्भं भ्रमन्निलिम्प निर्झरी विलोल विचिवल्लरी विराजमानमूर्धनि तगद् तगद् तगज्ज्वलल्ललाटपट्टपावके किशोर चंद्रशेखरे रतिर्मम त्वमन्मनि। धराधरेन्द्र नंदिनी विलास बंधुर स्फुरत् तगद् तगद् तगज्ज्वलल्ललाटपट्टपावके किशोर चंद्रशेखरे रतिर्मम त्वमन्मनि। ललाट चत्वरज्वलद्धनञ्जय स्फुलिङ्गभा निपीत पञ्चसायकं नमन्निलिम्पनायकं सुधामयूखलेखया विराजमान शेखरं महाकपालि सम्पदे शिरोजटालमस्तु नः। करालबालपट्टिकादगद्दगद्दगज्ज्वलद्धनञ्जयाधरीकृत प्रचण्ड पञ्चसायके धराधरेन्द्र नंदिनी कुचाग्र चित्रपत्र प्रकल्पनायक शिल्पिनी त्रिलोचने रतिर्मम। नवीन मेघ मंडली निरुद्ध दुर्धर स्फुरत् कुहू निशीत नीतमः प्रबंधबद्ध कंदरः निलिम्प निर्झरी धरस्तनोतु कृत्य सिंधुरः कलानिधान बंधुरः श्रियं जगद्धुरंधरः प्रफुल्ल नील पंकज प्रपंच कालिं प्रभावलंबि कंठ कंडली रुचि प्रबद्ध कंदरम स्मरच्छिदं पुरच्छिदं भवच्छिदं मखच्छिदं गलच्छिदं दकच्छिदं तमन्तकच्छिदं भजे। अगर्व सर्वमंगला कला कदम्ब मंजरी रस प्रवाह माधुरी विजृंभणा मधुव्रतम स्मरांतकं पुरांतकं भवांतकं मखांतकं गजांतकांतकांतकं तमन्तकांतकं भजे। चयत्वदब्रवी भ्रमभ्रमद्भुजङ्गमश्रेयसी धनञ्जयाहुतिकृत प्रचण्ड पञ्चसायके धराधरेन्द्र नंदिनी कुचाग्र चित्रपत्रक प्रकल्पनायक शिल्पिनी त्रिलोचने रतिर्मम। सदा शिवं भजाम्यहं शाश्वतं शिवालयं महाकाल महायोगिनं महातांडव साक्षिणं। शिव तांडव स्तोत्रम। जटाटवी गलज्जल प्रवाह पावित स्थले गलेवलंब्य लंबितां भुजंग तुंगमालिकां डमड्डमड्डमड्डमन्निनादवड्डमर्वयं चकार चंडतांडवं तनोतु नः शिवः शिवम्। जटागटाः सम्भं भ्रमन्निलिम्प निर्झरी विलोल विचिवल्लरी विराजमानमूर्धनि तगद् तगद् तगज्ज्वलल्ललाटपट्टपावके किशोर चंद्रशेखरे रतिर्मम त्वमन्मनि। धराधरेन्द्र नंदिनी विलास बंधुर स्फुरत् तगद् तगद् तगज्ज्वलल्ललाटपट्टपावके किशोर चंद्रशेखरे रतिर्मम त्वमन्मनि। ललाटचत्वरज्वलद्धनञ्जयस्फुलिङ्गभा निपीतपञ्चसायकं नमन्निलिम्पनायकम्। सुधामयूखलेखया विराजमानशेखरं महाकपालि सम्पदे शिरोजटालमस्तु नः। करालबालपट्टिकादगद्दगद्दगज्ज्वलद्धनञ्जयाधरीकृत्प्रचण्डपञ्चसायके धराधरेन्द्रनन्दिनी कुचाग्रचित्रपत्र प्रकल्पनायकशिल्पिनी त्रिलोचने रतिर्मम। नवीनमेघमण्डली निरुद्धदुर्धरस्फुरत्कुहू निशीतिनीतमः प्रबन्धबद्धकन्दरः निलिम्पनिर्झरी धरस्तनोतु कृत्यसिन्धुरः। कलानिधानबन्धुरः श्रियं जगद्धुरन्धरः प्रफुल्लनीलपङ्कजप्रपञ्चकालिं प्रभावलम्बिकण्ठकण्डली रुचिप्रबद्धकन्दरम्। स्मरच्छिदं पुरच्छिदं भवच्छिदं मखच्छिदं गलच्छिदं दकच्छिदं तमन्तकच्छिदं भजे। अगर्व सर्वमङ्गला कला कदम्ब मञ्जरी रसप्रवाह माधुरी विजृम्भणा मधुव्रतम्। स्मरान्तकं पुरान्तकं भवान्तकं मखान्तकं गजान्तकान्तकान्तकं तमन्तकान्तकं भजे। चयत्वदब्रवी भ्रमभ्रमद्भुजङ्गमश्रेयसी धनञ्जयाहुतीकृत प्रचण्डपञ्चसायके धराधरेन्द्रनन्दिनी कुचाग्र चित्रपत्रक प्रकल्पनायकशिल्पिनी त्रिलोचने रतिर्मम। सदा शिवं भजाम्यहं शाश्वतं शिवालयं महाकाल महायोगिनं महाताण्डवसाक्षिणम्। शिव तांडव स्तोत्रम। जटाटवी गलज्जल प्रवाह पावित स्थले गलेवलंब्य लंबितां भुजंग तुंग मालिकां डमड्डमड्डमड्डमन्निनादवड्डमर्वयं चकार चण्ड ताण्डवं तनोतु नः शिवः शिवम्। जटागटाः सम्भं भ्रमन्निलिम्प निर्झरी विलोल विचिवल्लरी विराजमानमूर्धनि तगद्दगद्दगज्ज्वलल्ललाटपट्टपावके किशोरचन्द्रशेखरे रतिर्मम त्वमन्मनि। धराधरेन्द्र नन्दिनी विलासबन्धुर्स्फुरद्दगद्दगद्दगज्ज्वलल्ललाटपट्टपावके किशोरचन्द्रशेखरे रतिर्मम त्वमन्मनि। ललाटचत्वरज्वलद्धनञ्जयस्फुलिङ्गभा निपीतपञ्चसायकं नमन्निलिम्पनायकम्। सुधामयूखलेखया विराजमानशेखरं महाकपालि सम्पदे शिरोजटालमस्तु नः। करालबालपट्टिकादगद्दगद्दगज्ज्वलद्धनञ्जयाधरीकृत्प्रचण्डपञ्चसायके धराधरेन्द्रनन्दिनी कुचाग्रचित्रपत्र प्रकल्पनायकशिल्पिनी त्रिलोचने रतिर्मम। नवीनमेघमण्डली निरुद्धदुर्धरस्फुरत्कुहू निशीतिनीतमः प्रबन्धबद्धकन्दरः निलिम्पनिर्झरी धरस्तनोतु कृत्यसिन्धुरः। कलानिधानबन्धुरः श्रियं जगद्धुरन्धरः प्रफुल्लनीलपङ्कजप्रपञ्चकालिं प्रभावलम्बिकण्ठकण्डली रुचिप्रबद्धकन्दरम्। स्मरच्छिदं पुरच्छिदं भवच्छिदं मखच्छिदं गलच्छिदं दकच्छिदं तमन्तकच्छिदं भजे। अगर्व सर्वमङ्गला कला कदम्ब मञ्जरी रसप्रवाह माधुरी विजृम्भणा मधुव्रतम्। स्मरान्तकं पुरान्तकं भवान्तकं मखान्तकं गजान्तकान्तकान्तकं तमन्तकान्तकं भजे। चयत्वदब्रवी भ्रमभ्रमद्भुजङ्गमश्रेयसी धनञ्जयाहुतीकृत प्रचण्डपञ्चसायके धराधरेन्द्रनन्दिनी कुचाग्र चित्रपत्रक प्रकल्पनायकशिल्पिनी त्रिलोचने रतिर्मम। सदा शिवं भजाम्यहं शाश्वतं शिवालयं महाकाल महायोगिनं महाताण्डवसाक्षिणम्।